अस्तु मन्यः मङ्गलाचरणं कुर्मः। ॐ विश्वानि देव सवितुर्दुरितानि परासुव यद्भद्रं तन्न आसुव यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः सर्ष्ये चामृताय च। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् अमरकोशः इत्याख्यस्य ग्रन्थस्य तत्र प्रथमं वर्गं स्वर्गवर्गं पठन्तः स्मः। अस्य स्वर्गवर्गस्य अस्माकं क्रमे त्रयोविंशः पाठः गतपाठः प्रवृत्तः। तत्र बलरामस्य एकविंशतिः यानि नामानि, तेषु नामसु अवशिष्टानि नामानि एकेन पद्येन पठितानि। तत्पद्यम् इत्थमासीत्। नीलाम्बरो रौहिणेयस्तालाङ्को मुसलीहली सङ्कर्षणः सीरपाणिः कालिन्दी भेदनो बलः इति तत्र पठितम्। ततः इदानीं चतुर्विंशस्य पाठस्य आरम्भः भवति स्वर्गवर्गस्य। तत्र अधुना कामस्य पर्यायशब्दाः पठनीयाः वर्तन्ते। क्षणमेकम्। आम्। एकविंशतिः कामस्य, सप्तदश बलभद्रस्य। हाँ हाँ, सम्यक् सम्यक्, तदेव मम अत्रैव सन्देहः आसीत्। अत्र सम्यक् करोमि। हा, सप्तदश बलभद्रस्य नामानि सम्यगेव उक्तम्। नमस्ते महोदय। अस्तु। आ, हा, इदानीम् एतदग्रे लिखामि। क्षणम्। हा, तत्र सप्तदश बलरामस्य नामानि पठितानि। एकविंशतिः कामदेवस्य। तत्र एकं श्लोकमादाय चिन्तनमद्य करिष्यामः। पञ्चविंशः श्लोकः, षड्विंशः अग्रे पठिष्यते। सम्यक्। अस्तु। हा। मदनो मन्मथो मारः प्रद्युम्नो मीनकेतनः कन्दर्पो दर्पको नङ्गः कामः पञ्चशरस्मरः इति। तत्र आद्यं नाम भवन्तः पश्यन्तः सन्ति एव, मदनः इति। तस्य व्युत्पादनं कथम् इति पश्यामः। किं कथयति व्याख्याता, पश्यन्तु। मदी हर्षग्लेपनयोः इति। हम्म। एषः क्षणमेक धातुः भवद्भिः श्रुतः स्यात्, न श्रुतः एव अस्ति, पठितः अपि स्यात्। तस्य भाषान्तरेणापि एकवारं भवन्तः अर्थान् पश्यन्तु। हा, मदी हर्षग्लेपनयोः। हर्षार्थः तु अस्ति एव। ग्लेपनं नाम एतत् पश्यन्तु अत्र। टु बि टायर्ड्, टु बि डिस्टर्ब्ड, डिस्ट्रेस्ड, डिस्ट्रेस्ड। हाँ, थकना, शांत होना। अस्तु। यतः धातोः अर्थः किञ्चित् गृहीतः यदि, तर्हि तत्र एकम् अनुमानं भवति शब्दस्य व्युत्पत्तिलभ्यम् अर्थं सम्यक्तया अवगन्तुम्। मदयति
अपि च किङ्गणीयः एषः धातुः अस्माभिः लक्षितः। भ्वादौ अपि अस्ति, दिवादौ अपि अस्ति। भ्वादौ चेत् तर्हि तु तदेव मदति मदतः मदन्ति। दिवादौ चेत् मद्यति मद्यतः मद्यन्ति, एवं भविष्यन्ति रूपाणि। परन्तु अत्र यः विग्रहः कृतः दृश्यते सः णिजन्त क्रियापदं प्रयुज्य कृतः अस्ति, मदयति इति। नाम हर्षं कारयति अथवा ग्लेपनं कारयति। एतत् उभयमपि दृश्यते कामप्रवृत्तौ। सम्यक्। कामः नाम इच्छा, सा च कीदृशी अपि भवितुमर्हति। हा, तर्हि विशिष्य यः कामदेवनाम्ना इति प्रसिद्धः, तस्य पर्यायवाचकानाम् अत्र वयं वर्णनं कुर्वन्तः स्मः। इच्छारूपः सः कामः वस्तुतः सर्वेषु भवति। तेन हर्षः अपि भवति, न हर्षमपि कारयति ग्लेपनमपि कारयति कः, कामः। अतः सः मदनः अस्ति। तर्हि मद धातोः णिच् णिजन्तात् ल्युट्, ल्युटः अवशिष्यते यु, मद णिच् यु, मद इ यु, मदि यु। णेः लोपः भवति णेरणिटि इत्यनेन मद। यु स्थाने योरनाकु इत्यनेन अनादेशः, मद अन मदन। हम्म, एवं भवति। ततः मदनः इति रूपं सिद्धं भवति, तावदेव। नपुंसके भवति खलु महोदय? किम्? युवोरनाको इति अन इति। न न न, योरनाकु इत्यनेन तु आदेशः क्रियते यु स्थाने न न न, अन इति आदेशः अ- तत्र नपुंसके न भवति वा? नपुंसके ल्युट् इति प्रत्ययः भवति। ल्युट् च इत्यनेन सः भिन्नः। एषः ल्यु प्रत्ययः नन्दिग्रहि ल्यु, पचादिभ्यो ओ, ल्युणिन्य च। अस्तु अस्तु। अत्र पश्यतु भवति, ल्यु प्रत्ययः, एषः भेदः अस्ति। स्पष्टम्? स्पष्ट। मन्मथः इति अपरं नाम अस्ति। विशिष्टा व्युत्पत्तिः अस्ति मन्मथ शब्दस्य, पश्यन्तु। अत्र शब्दद्वयं ज्ञातव्यं। मत् इति एकः शब्दः, अपि च मथ इति द्वितीयः शब्दः। प्रथमः शब्दः, द्वयोः शब्दयोः मेलनेन एषः शब्दः जातः अस्ति, मत् इति मथ इति च। तर्हि अनयोः द्वयोः अपि रूपसिद्धिं बोधयन् अस्ति ग्रन्थकारः, पश्यन्तु। मननं मत्, अर्थात् मत् किं भवति, मननं भवति। तस्य सरलार्थं कथयति, चेतना। हम्म? मत् अर्थात् चेतना। कथमयम् अर्थः लभ्यते? यतत्र यः धातुः अस्ति सः मन धातुः भवति। मन संज्ञाने एतादृशेषु अर्थेषु मन धातुः भवति। सम्पदादिभ्यः क्विप् इति वार्तिकेन क्विप् प्रत्ययः उच्यते। सम्यक्। क्विपः सर्वलोपः कथं भवति इति बहुवारं श्रुतमस्ति अस्माभिः, वेरपृक्तस्य इत्यादि सहितं लोपं कुर्मः क्विपः। का स्थितिः जायते, मत् न मन् इति स्थितिः जायते। का स्थितिः जायते, मन्, यत् धातुः नकारान्तः अस्ति, मन् इति। ततः अन्यदेकं वार्तिकं, गमादीनां कौ क्वौ, क्वि अथवा क्विप् परतः यदा भवति तदा गम इत्यादि गणे पठितानां धातूनां नकारस्य लोपः भवति। तर्हि मन् इत्यत्र नकारस्य लोपः जातः, तर्हि किम् अवशिष्टं, म। हम्म? तदनन्तरमेकं सूत्रमस्ति, ह्रस्वस्य पिति कृति तुक् इत्यनेन तुगागमः भवति। तस्य त इति अवशिष्यते मत् इति रूपं सिद्धं भवति। तर्हि मत् एतस्य कोऽर्थः, चेतना इति अर्थः।
समीचीनम्। ततः मथतीति, मथः, कोऽर्थः मथः? मथति, यः मथति सः मथः, मथे विलोडने। हम्म? अत्र नन्दिग्रहि पचादिभ्यो ल्युणिन्या च हितेनेन अच् प्रत्यय मथ अ, एदित् अस्ति एषः धातुः, एकारस्य इत संज्ञा भवति, मथ अवशिष्यते। तर्हि मथ अ मथ। ततः षष्ठी समासः क्रियते मान्यः। मत शब्दः साधितः खलु, षष्ठी एकवचने मतः मथः, मन्मथः। नाम मथः विलोडकः, जो हमारी अंतश्चेतना को हिला देता है, अंतः अंतः विद्यमानायाः चेतनायाः आलोडनं करोति, क्वचित् आसक्तिम उत्पाद्य। हम्म? पूरा अंदर से जो हमारे अस्तित्व को हिला करके रख देता है, तादृशः भवति मन्मथः। हम्म? यस्य नाशार्थम अथवा यस्मिन् निग्रहार्थम स्वयं भगवता शिवेनापि तृतीयं नेत्रम् उद्घाटयितुम् आपतितम्, तर्हि अस्मादृशः तु सामान्यः। अतः तथा चेतनायाः मथनं करोति, आलोडनं करोति, विलोडनं करोति, अतः सः मन्मथः भवति इति। मारः इत्यस्ति, पश्यन्तु। हम्म? अस्मिन् विषये किं म्रियन्ते अनेन। हैं? कामदेव मारता भी है, हाँ, अपि च म्रियन्ते अनेन कर्णे घञ्। हाँ, मृङ् प्राणत्यागे इति एकः धातुः अस्ति, नाम अनेन मरणं प्राप्नुवन्ति जनाः। वस्तुतः सत्यमस्ति। सृष्टौ मानवः प्रेषितः ईश्वरेण, अथवा सृष्टिचक्रे मानवः कृतः। तर्हि मानवस्य नाशार्थं कश्चन तेन मानवे गुणविशेषः अपि, अथवा दुर्गुणविशेषः अपि उत्पादनीयः खलु, अन्यथा मानवः कदापि मरणमेव न प्राप्नुयात्। सः कः? सः अस्ति मुख्यः कामः, एवं खलु। मानवः विविधाः इच्छाः करोति, तासाम् इच्छानां दासः सन् जीवने बहुविधानि कार्याणि करोति। दुष्टाः इच्छाः करोति यदि, अथवा अधर्मरूपेण इच्छाः करोति यदि, तर्हि तु निश्चयेन झटिति एव मरणं भवति। उत्तमाः इच्छाः करोति यदि, तदापि मरणं भवति। मरणम् उभयथा भविष्यति, आत्मानं रक्षितुं न शक्नोति। तत् कथं तद् वदामि। वेदः कथयति, ब्रह्मचर्येण तपसा देवा मृत्युम् अपाघ्नत इति। कोऽर्थः? नाम ये ब्रह्मचर्यव्रतं धारयन्ति, अक्षुण्ण ब्रह्मचर्यव्रतं धारयन्ति, अखण्ड ब्रह्मचर्यव्रतं धारयन्ति, ते देवाः जायन्ते, ते मानवाः अपि देवाः भवन्ति। अपि च ते मृत्युम् अपाघ्न, ते मृत्योः उपरि अपि विजयं प्राप्तुं शक्नुवन्ति, ते कदापि मरणं न प्राप्नुवन्ति। उदाहरणाय इतिहासे बहवः तादृशाः जाताः। अस्माकं भीष्मपितामहः शरैश्छिन्नम् अस्ति शरीरं चेदपि मरणं तस्य अधीने अस्ति, यदा इच्छामि तदा एव मया मरणं प्राप्तव्यम्। ब्रह्मचर्य बलम् आसीत् तत्, परन्तु क्वचित् तस्मिन्नपि कामः आसीत्, काश्चन इच्छाः आसन्। न, एकं कामशब्दस्य नाम एकप्रकारेण किमपि सेक्चुअल् गतिविधिः एव कामः इति न, तद् विहाय अपि अस्माकं या कापि इच्छा सा कामशब्देन, यथा कमुकान्तौ इति धातुः अस्ति वस्तुतः मूले,
कामस्य मूले कः धातु? कमु कान्तु। कमु कान्तिः नाम तत्र इच्छा इति उच्यते। अतः कुत्रचिद्वा भवतु एषः कामः मारणस्य हेतुः भवति। आजीवनं ब्रह्मचारी अस्ति, कश्चन मुनिः अस्ति, योगी अस्ति, उच्चकोटि स्थानं प्राप्तवान् अस्ति कश्चन योगी, तस्यापि अन्ततः कश्चन कामः भवति, काचित् इच्छा भवति। का इच्छा भवति? मया मोक्षः प्राप्तव्यः इति इच्छा भवति। मया संसारबन्धनात् विमुक्तेन सता ईश्वरेण ईश्वरीय शाश्वते आनन्दे मया विलीनेन भाव्यम् इति इच्छा भवति। अतः सः कामः मोक्ष मोक्षं दापयति यः कामः, अथवा मोक्षस्य इच्छां जागरयति अन्तः यः कामः, सः तस्य एतत् शरीरस्य मरणं कर्तुं हेतुः भवति। अतः म्रियन्ते अनेन इति उक्तम्। मारयति वा? एषः मारयति अपि, तत्तु अस्ति एव, साक्षात् दृश्यते। धर्ममार्गेण कामप्रवृत्तिः वा अधर्ममार्गेण कामप्रवृत्तिः, उभयथा सः मारयति एव। इदानीं यथा गृहस्थे प्रविष्टाः भवामः वयं, तत्र शरीरकामेन सहितम् अन्यविधकामाः ये भवन्ति तेषु प्रवृत्तिः भवति मानवस्य। तेन मानवस्य शरीरगतशक्तेः अपि ह्रासः जायते, मन्दं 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 सः मरणोन्मुखः भवति, तस्य शक्तीनां ह्रासः भवति। अखण्डब्रह्मचारिणः तथा न भवति। सः तु तस्य तु तेजः भिन्नम् एव भवति, शक्तिः भिन्ना एव भवति, परन्तु अन्ततः सः अपि मरणम् इच्छति, अतः तस्यापि मोक्षे इच्छा अस्ति। सामान्यजनस्य सांसारिकपदार्थेषु इच्छा अस्ति चेत् तस्य मोक्षे इच्छा अस्ति, अतः मारणं तु तस्यापि कारयति एव कामः। अतः एषः कामः मारः इत्युच्यते। मारयति इति वा इति पक्षे मृङ् धातोः तदेव णिच् प्रत्ययः भवति। ततः मृ णिच् मृ इ अचन्यणिति तेनेन वृद्धिः भवति। मार इ मारी, नन्दिगृहीपचादिभिर्णिन् चैतन्येन अच भवति मारी अ, क्षन्तव्य। ततः रेफोत्रवर्तिनः इकारस्य नाम णिचः णेर्णिट् इत्यनेन लोपः भवति। मार अ मारा, विभक्तिकार्ये कृते माराः इति रूपं सिद्धं भवति इति भावः। अग्रिमं पश्यन्तु, प्रद्युम्नः इति कथं निर्वचनमुच्यते? प्रकृष्टं द्युम्नम् अर्थात् बलम्। द्युम्न इति शब्दस्य कः अर्थः कृतः अस्ति? बलम् इति। तत्र द्युम्न इति शब्दस्य द्युम् अर्थात् अग्निं मनति, अभ्यस्यति अस्मै इति द्युम्नः इति उच्यते इति निर्वचनं तत्र उच्यते। धनम् इत्यपि अस्य अर्थः भवति, बलम् इत्यपि अर्थः भवति, बहवः अर्थाः भवन्ति। नाम द्यु उपपदे मनाधातोः कप् प्रत्ययं कृत्वा द्युम्न शब्दः सिद्धः भवति। द्यु इति उपपदे म्नाधातोः आतोनुपसर्गे कः इत्यनेन कप् प्रत्ययं कृत्वा म्ना इति आकारस्य लोपः भवति, म्न इति अवशिष्यते। म्न प्लस् अ म्न कप् प्रत्ययस्य अ अवशिष्यते, द्युम्न द्युम्न। द्यु शब्दः अपि सिद्ध्यति द्यु शब्दात् क्विप् द्यु धातोः क्विप् प्रत्ययं कृत्वा, तत्सर्वम् अग्रे विस्तरेण चर्चिष्यते। सद्यः अत्र द्युम्नं नाम बलम्। तर्हि प्रकृष्टं द्युम्नं यस्य, कामस्य बहु बलं भवति। प्राणिषु यदि ईश्वरभक्तेः अनन्तरं कोऽपि बलवान् अस्ति चेत् कामः एव। आम्, वस्तुतः यः अन्तःकरणेन ईश्वरस्य भक्तः भवति
कामः तस्य अनिष्टं न करोति, परन्तु सः सत्वचित्तेन ईश्वरस्य भक्तः स्यात्। कामः तस्मिन् भविष्यति, परन्तु सः धर्मयुक्तः कामः भविष्यति, तस्य अनिष्टं न करिष्यति। अतः सामान्यो वा भवतु कीदृशो वा भवतु, सर्वेषु अपि अस्य महद्बलम् अस्ति, अतः एव एषः प्रद्युम्नः इत्युच्यते। हम्म। प्रकृष्टं बलम् अस्ति अस्य। वस्तुतः अस्मिन् जगति यत्किमपि अनिष्टं जायमानम् अस्ति, उत्तमं जायमानम् अस्ति, तदपि यत्किमपि अनिष्टं जायमानम् अस्ति तदपि तत्र कामः एव कारणम्। दुष्टाः इच्छन्ति अस्माकमेव वर्चस्वं सर्वत्र भवतु, अस्माकं मतस्य एव सर्वत्र अङ्गीकारः भवतु, अतः निर्दोषानपि मारयन्तः सन्ति। तत्र कामः एव हेतुः, ते तथा दुष्टाम् इच्छां कुर्वन्तः सन्ति, अतो कामः तथा तेषु तथा कारयन्नस्ति इति। ततः मीनकेतनः इति अस्ति, तद्विषये किं कथयति पश्यन्तु। मीनशब्दः जलचरोपलक्षणार्थः, नाम प्रकृते मीनशब्दः केवलं मत्स्यवाचकः अस्ति इति नास्ति इति अत्र उच्यते। न सामान्यतया यः कोऽपि जलचरः, जले यः यः कोऽपि चरति, जले यः कोऽपि भवति, सः मीनः अत्र विवक्षितः अस्ति। हम्म। मी धातोः औणादिके नक् प्रत्यये कृते मीनशब्दः सिद्धः भवति, अग्रे विस्तरेण चर्चा भविष्यति। तर्हि मीनः अत्र मकरार्थे प्रयुक्तः अस्ति, अतः मकरः अपि एकः जलचरः अस्ति। सः मकरः केतनम् अर्थात् ध्वजः यस्य, एवं खलु। तत्र केतनशब्दः ध्वजार्थे भवति मान्यः। कित् धातोः ल्युट् प्रत्यये धातोः उपधः लघुपदगुणे च कृते केत अन केतन इति शब्दः सिद्धः भवति। तर्हि मकराकृतिः यस्य ध्वजे भवति सः मीनः भवति, सः मीनकेतनः भवति कामदेवः इति बहुव्रीहिः अत्र अस्ति। कन्दर्पः इत्यस्ति अग्रे, अस्य व्युत्पत्तिं पश्यन्तु। कम् इति अव्ययम्, अव्यये अत्र दोषवशः जातमस्ति, अव्ययम् इति वक्तव्यम्। कम् इति अव्ययम् कुत्साय नाम निन्दार्थे वर्तते। तर्हि कं दर्पः यस्य, सः कन्दर्पः भवति इति। तर्हि तत्र दर्पः इत्यस्य तत्र हर्षः, अहङ्कारः, अभिमानम् इत्यपि अर्थः भवति। मोहनम् अस्ति खलु, दृपहर्षमोहनयोः, अत्र पश्यतु दृपहर्षमोहनयोः, तत् कुत्सितम् अस्ति, अस्य दुष्टम् अस्ति, अतः सः कन्दर्पः भवति। पचाद्यच्, कुत्सितं कुतः अस्ति नाम, यद्यपि मानवः धर्मभीत्या अथवा बुद्ध्या धर्माधर्मं विवेच्य मया इदं न कर्तव्यम् इति विचिन्त्य उत्तमं मार्गम् अनुसरति, परन्तु एषः दुष्टः कामः तस्मिन् जने अथवा कस्मिंश्चिदपि जने कुत्सितभावम् अवश्यम् उत्पादयति। अरे अहम् एवं कुर्यां तर्हि कथं स्यात्, बहु उत्तमं स्यात् खलु। अहं कुत्रचित् गत्वा चौर्यं कृत्वा मम सविधे अनुक्षणमेव कोटिशां सर्वेभ्यः अधिकः धनाढ्यः सम्पन्नः स्याम् इति एकवारं तादृशम् इच्छाम् उत्पादयति, परन्तु अनुक्षणमेव
उत्तमः जनः अथवा ईश्वरभक्तेः प्राबल्यकारणेन सः चिन्तयति नैव नैव एवं न करणीयम् एवमेव अहम् अगम्यया साकं मम सम्बन्धं स्थापयामि इति कदाचित् अन्तः तथा दुष्टं भावम् आनयति परन्तु अनुक्षणं कदाचित् जनः निर्णयं करोति न तत् सम्यक् नास्ति नाम अतः तस्य दर्पः कुत्सितः अस्ति अतः सः कन्दर्पः इत्युच्यते इति भावः अत्र व्युत्पत्तौ अवगन्तव्यः तत्र किमुक्तवान् दृपहर्षमोहनः पचाद्यच् आम् दृपधातु दर्पः इत्यस्य व्युत्पत्तिं कथयन् अस्ति दृपधातोः अच् प्रत्ययः भवति तस्य अ अवशिष्यते पुगन्तलघुपदस्य च एतेन लघुपदगुणे सति दर्प अदर्पः इति रूपं सिद्धं भवति अन्यः अपि प्रकारः उक्तः कं सुखम् अपि भवति सुखमर्थे सुखार्थे अपि अस्ति दुष्टार्थे अपि अस्ति तत्र नाम सुखे कम् अर्थात् सुखे अव्ययमस्ति अथवा तेन नाम सुखेन दृप्यति एवमपि अर्थः भवितुमर्हति सुखेन दृप्यति नाम हर्षं प्राप्नोति अथवा मोहनं प्राप्नोति सुखेन इत्यपि भवति तर्हि नाम यत्र धर्ममार्गेण तत्र सुखप्राप्तिः जायमाना अस्ति अतः सः कन्दर्पः यत्र कुत्सितः भावः अस्ति अतः अपि सः कन्दर्पः अस्ति यतः कं शब्दः सुखार्थे अपि वर्तते कुत्सार्थे अपि वर्तते इति उभयथापि व्युत्पत्तिः सम्भवति समीचीनम् अग्रे पश्यन्तु दर्पकः इति अस्ति तद्विषये किं कथयति आम् दर्पयति इति दर्पकः दृप् धातुः स एव दृपहर्षमोहनयोः इति दिवादिगणस्थः धातुः तस्मात् णिच् धातोः लघुपदगुणः दर्पि इति जायते ततः णुल् णुल् त्रिचौ इत्यनेन णुलः वु अवशिष्यते दर्पि वु तस्य अकादेशः दर्पि अक णेरणिट् इत्यनेन णेर्लोपः दर्प अक दर्पकः नाम हर्षं जनयति अथवा मोहनं जनयति एवं खलु मुह् धातोः मोहनशब्दः ल्युट् इत्यादिकं कृत्वा सिद्ध्यति अग्रे चिन्तनं करिष्यामि अनङ्गः अपि अस्ति सः महोदय दर्पि दर्प कथम् अभवत् हाँ दर्पि अणुल् अणुलः अकादेश दर्पि अक णेरणिटि इत्यनेन णिचः लोपः णिच् अर्थात् दर्पि इत्यत्र यः इकारः श्रूयते सः णिच् ओ एव अस्तु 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 तस्य लोपः दर्पकः इति सिद्ध्यति अनङ्गः अपि अस्ति सः नास्ति अङ्गम् अस्य अङ्गं नाम शरीरम् अथवा अवयवं नास्ति तस्य आकाररहितम् अस्ति अतः अनङ्गः अस्ति सः नाम सः तु कश्चन भावः अस्ति काचित् प्रवृत्तिः अस्ति यस्याः प्रवृत्तेः आकारः नास्ति सा प्रवृत्तिः यद्यपि आकारान् जनयति सृष्टिः हिंसा मरणं मारणम् आकर्षणम् इत्यादि आकारान् जनयति परन्तु स्वयं तस्य आकारः नास्ति अतः सः अनङ्गः अस्ति न अङ्गम् अन्यथापि व्युत्पत्तिः उच्यते न अङ्गम् अर्थात् ज्ञानम् अस्मात् नाम यदा एतत् उपस्थितं भवति तदा अस्य कारणात् ज्ञानं न भवति किमपि तदा तस्य कामस्य सन्तृप्तिः कथञ्चिद्वा भवतु इत्येव न भूयते अत एव एका उक्तिः अपि श्रूयते कामातुराणां न भयं न लज्जा कामातुराः ये जायन्ते तेषां भयमपि न भवति लज्जापि न भवति अत एव दुष्टानि दुष्टानि कार्याणि अपि लोके श्रूयन्ते केनचन कस्यचित् बालिकायाः अथवा कथञ्चित् दश दश यवनाः मिलित्वा महिलायाः मारणम् इत्यादिकं रेप् इति नाम यदा बुद्ध्यारूढं भवति तदा भयं लज्जा उभयमपि नश्यति तादृशं भवति अतः तत् अनङ्गम् कामः यः प्रसिद्धः यत् प्रसिद्धं नाम अस्ति एव
हाँ, काम्यते अनेन इति, नाम येन इष्यते, नाम यस्य प्रभावेण जनाः इच्छां कुर्वन्ति, अतः सः कामः। तत् कमु कान्तौ इति धातुः उक्तः खलु मया, कान्तिः नाम इच्छा, तस्मात् पुंसि संज्ञायां घः प्रायेण इत्यनेन घः प्रत्ययः भवति। परन्तु ततः अपि पूर्वं कमेर्णिङ् इत्यनेन णिङ् प्रत्ययः भवति। कमेर्णिङ् इति सूत्रमेव अस्ति अष्टाध्याय्यां। कम कमु उदित धातु अस्ति, उकारस्य इति संज्ञा, कम णिङ्, कम णिङः इ अवशिष्यते, कम इ अत उपधा इत्यनेन उपधावृत्ति, काम इ कामि। ततः पुंसि संज्ञायां घः प्रायेण इत्यनेन सूत्रेण घः प्रत्ययो भवति। कामि अ, घ एतस्य अ अवशिष्यते, कामि अ, तत्र णिट् इत्यनेन णिचः लोपः, काम अ काम इति रूपं सिद्धं भवति। सम्यक्। अग्रे अस्ति पञ्चशरः। पञ्चशराः अर्थात् बाणाः अस्य। पञ्चन इति संख्यावाचकः शब्दः भवति। शरशब्द शृणाति इति शरः, नाम हिनस्ति, हिंसां करोति यः, सः शरः भवति। शरं नपुंसकलिङ्गे अपि अस्ति, पुल्लिङ्गे अपि अस्ति। तस्य पञ्चशराः प्रसिद्धाः सन्ति। उन्मादनम् अर्थात् उन्मादम् उत्पादयति, बुद्धौ बुद्धिभ्रमं कारयति। तापनं सन्तापं कारयति, यावत्पर्यन्तं तस्य सन्तृप्तिः न भवति अन्तः कोलाहलः एव भवति। शोषणं, कामः यं गृह्णाति तं शोषयति अपि, यावत्पर्यन्तं तस्य निवृत्तिः न भवति। अत्र वैद्यकशास्त्रस्य विषये अपि किञ्चित् वदामि। आर्य एषः कः कः भट्टः अस्ति एकः, वाग्भट्टादयः चरकादयः गृहस्थिनां कृते विशिष्य कथयन्ति। गृहस्थाश्रमे प्रविष्टैः वेगानां धारणं न करणीयं, तद्वत् कामवेगस्य अपि धारणं न करणीयम्, अन्यथा तेषां झटिति एव नाशः भविष्यति इत्यपि अस्ति। कश्चन गृहस्थी भोगजीवने यः प्रविष्टः अस्ति, स कामानां बलात् अवरोधं करिष्यति, यः कोऽपि शारीरिककामः वा यः कोऽपि कामः, तर्हि तस्य शोषणं भवति। शोषणं नाम स शुष्कः, नाम रोगाः गृह्णन्ति। अतः वेगान् न धारय इति अस्ति आयुर्वेदशास्त्रे। अतः शोषणमपि तस्य एकः बाणः अस्ति, शोषणं। स्तम्भनं, स्तम्भनमपि करोति। स्तम्भनं नाम तदेव, विना शस्त्रेण विना अस्त्रेण कस्यचित् विनाशः तत् स्तम्भनम् इत्युच्यते। अतः तदपि कारयति। अतः एतादृशाः पञ्चबाणाः, इतोपि सम्मोहनः, सम्मोहनः अपि तस्य एकः बाणः अस्ति। एते पञ्चबाणाः प्रकीर्तिताः वर्तन्ते अस्य कामदेवस्य, अतः पञ्चशराः अस्य सन्ति इति। अतः पञ्चशरः, पञ्चशराः यस्य इति बहुव्रीहि, पञ्चशरः सः कामः भवति। स्मरः इत्यपि नाम अस्ति। स्मरति, स्मरयति, उत्कण्ठयति। स्मरयति इत्यस्य स्मृधातुः चिन्तार्थकः भवति, परन्तु अत्र कः अर्थः, उत्कण्ठयति, न उत्कण्ठां जनयति। एतत् तु मया प्राप्तव्यमेव। कस्यचित् पदार्थविशेषस्य प्राप्त्यर्थं प्रबलाम् उत्कण्ठाम्, इच्छाम् अन्तः उत्पादयति, अतः सः कामः अस्ति, स्मरः अस्ति। तर्हि स्मृधातोः णिच् आदौ करणीयः। स्मृ णिच् धातोः वृद्धिः भवति, स्मार इ, ततः पचाद्यचित्तेन अच् भवति, स्मार अ, स्मारी अ, णिर्णिटि इत्यनेन णिचः लोपः भवति, स्मार अ, पुनः अत्र उपधा ह्रस्वः भवति। तदर्थं
घटादयो मितः मितां ह्रस्वः इत्यादि अनुशासनं दशगणी मध्ये द्रष्टुं शक्यते। मितां ह्रस्वः कानिचन वार्तिकानि अपि सन्ति, उपधायाः ह्रस्वः भवति। स्मर अ स्मर, ततः स्मरः इति प्रयोगः सिद्धः भवति। स्मर इति स्मृ धातोः लोट् लकारस्य मध्यपुरुषस्य एकवचनस्य क्रियापदमपि भवति, परन्तु तत्र विसर्गः न भवति। अत एव स्मर वारं वारं मानस स्मरनन्दकुमारम्। एतादृशानि प्रसिद्धानि भजनानि अपि कृष्णस्य श्रूयन्ते। तत्र स्मर नाम स्मरणं कुरु इत्यर्थः, परन्तु एतत्तु भिन्नम्। अत्र तु स्मरः इति पदम् अस्ति, कामार्थे वर्तते इति। समीचीनम्। एवं कानिचन नामानि अत्र अद्य पठितानि। येषु पञ्चविंशे श्लोके भवतां कापि शङ्का अस्ति तर्हि पृच्छन्तु। अग्रिमं श्लोकम् अग्रिमे पाठे पठिष्यामः। शङ्का यदि अधुना नास्ति तर्हि समूहे पृष्टानां प्रश्नानां समाधानं वदामि। अस्तु। महोदय नमस्ते महोदय। स्मर इति शब्दस्य व्युत्पत्ति पुनः वदतु महोदय। अत्र स्थितं अन्तिमम् हा, अन्तिमं पदम्। हा, स्मरयति अर्थात् उत्कण्ठयति, अन्तः उत्कण्ठां जनयति इति भावः। यः सः स्मरः भवति। स्मृधातोः आदौ अत्र णिच् करणीयः, हेतुमति च इत्यनेन हेतुमण् स्मरणिच् धातोः वृद्धि भवति, स्मार इ स्मारि, ततः पचाद्यच् इत्यनेन अच् भवति, नन्दिग्रही पचादि भिलुणि न्यच इत्यनेन स्मारि अ णैरिणिटि इलोपः पुनः ह्रस्वः भवति। स्मारि इत्यत्र उपधा अस्ति खलु, आ तस्य ह्रस्वः भवति। मितां ह्रस्व इति सूत्रं द्रष्टव्यं। तत्र वार्तिकानि अपि कानिचन सन्ति, तत्रत्यं प्रकरणं द्रष्टव्यं। दशगणि मध्ये तत्र लप्स्यते प्रायः मितां ह्रस्व इत्यनेन, परन्तु स्मृधातुः मित् अस्ति वा न वा इति एकवारं द्रष्टव्यं। सः विषयः अधुना मम उपस्थितः नास्ति। मितां ह्रस्वः इत्यत्र दशगण्यां तत्र जृजनि इत्यादीनि वार्तिकानि अपि सन्ति, तानि द्रष्टव्यानि। एकक्षणं किञ्चित् पश्यामि एव अत्र। मितां ह्रस्वः अत्र न। अस्ति मृतां ह्रस्वः इति हा, मित् तत्र संज्ञकस्य अङ्गस्य उपधावर्गस्य णिच् प्रत्ययः ह्रस्वादेशः भवति, परन्तु मित्सु एषः स्मृधातुः अस्ति वा इति द्रष्टव्यं। यतः तत्र घटादयो मितः इत्युक्तं वर्तते, गणसूत्रम् अस्ति तत्। घटादयो मितः इति चुरादिगणस्थम् एकं सूत्रं वर्तते। तत्रैव कश्चन किमपि सूत्रमपि अस्ति, क्षन्तव्यं, वार्तिकानि अपि सन्ति तत्र कानिचन। अतः अत्र उपधायाः ह्रस्वः द्रष्टव्यः, अवगन्तव्यः। तदर्थं मया क्लू किञ्चित् दत्तं, मितां ह्रस्वः। एक्साक्ट् अत्र वार्तिकम् अथवा वचनं किं तदेकवारम् अन्वेष्टव्यं। भवन्तः पश्यन्तु। न महोदय, गणसूत्रेषु अष्टाध्यायी.com मध्ये अपि दत्तेषु महोदय हा, हा, स्मरयति इत्यत्र तु मितां धातु ह्रस्वः इति एव अस्ति। इत्येव खलु। हम्म। धातु पाठे हम्म। गणसूत्राणि अपि उक्तानि महोदय। हा, धातुपाठे सन्ति अष्टाध्यायी.com मध्ये अपि। स्युः स्युः स्युः। तत्र अत्र कुत्र सन्ति धातुपाठे? अत्र वदति वा भवान्? अत्र पृथक्तया सन्ति वा? फिल्टर्स् मध्ये गच्छतु महोदय। फिल्टर्स्, धातुपाठे फिल्टर्स्। धातुपाठः एड् फिल्टर्स् इत्युक्ते महोदय। एड् फिल्टर्स्। अधः गच्छतु महोदय, अधः। अधः अत्र महोदय पश्यतु। किञ्चित् किञ्चित् अपि अधः महोदय, किञ्चित् किञ्चित् अपि उपरि अधः। अधः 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 हा, अधः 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 महोदय, हम्म, अधः महोदय, अधः।
गणसूत्राणि एतानि वा? आम् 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 महोदय, अत्रैव अत्रैव महोदय। 30 धातु सिलेक्टेड। क्लिक हियर टू सी। हाँ एतदस्ति खलु। जनि जृष क्नसुरञ्जोमन्ताश्च अमन्ताश्च स्मर अमन्तः नास्ति। जनि जृष घटादयो मित घटादिषु स्यात् तर्हि। न कम्यचमाशमो दर्शने यमपरिवेशने घटादयः शितः तर्हि चर्गरीदञ्च स्वादयः। अस्तु अत्र पश्यामः एकक्षणम्। अयमपि अस्ति उपायः। प्रायः विजयमहोदय दृष्टवती वा? अत्र पश्यतु। न परन्तु तस्य तु स्मारयति भवति खलु। क्षणमेकं क्षणं महोदय स्मरति महोदय कञ्चित् अर्थविशेषे अहं मन्ये महोदय। एकक्षणं। अत्र आध्यायने महोदय, आध्यायने इति अर्थे अत्र घटादि गणे पाठितं अणिजन्तं महोदय। किं रूपं दत्तमस्ति अत्र? स्मरयति। यस् यस् यस्। स्मार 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 मितां ह्रस्वः। तदेव यद् मया उक्तं तदेव। तर्हि घटादिषु अन्तर्भावः करणीयः। घटादयो मितः। एतेन अस्य मित्वं भवति। कस्य? स्मृधातोः मित्वम् अतिदिश्यते। अतः मितां ह्रस्व इत्यनेन ह्रस्व वक्तव्यः। तावदेव। अवगतं अन्यः अपि तत्र प्रकारः अस्ति। पश्यतु अत्र उक्तः अस्ति स्मर्यते अनेन इति वा। नाम येन स्मर्यते, स्मरणं भवति विषयाणाम्। हा? अतः तथा चेत् तत्र णिचः अपेक्षा एव नास्ति। तर्हि स्मृ धातोः पुंसि संज्ञायां घः प्रायेण इत्यनेन घः प्रत्ययः करणीयः। स्मृ घ घ एतस्य अ अवशिष्यते। धातोः गुणः केन? सार्वधातुकारधातुके इत्यनेन स्मर स्मर। ततः विभक्तिकार्ये कृत स्मरः इति रूपं सिद्धं भवति। समीचीनम्। महोदय, अत्र मार् इत्यपि महोदय, मार्यति इति महोदय, मार्यति इत्युक्ते प्रयोजककर्ता इति अस्ति महोदय। नाम मार्यति। एषः प्रयोजकः एव कामः। मारणक्रिया न स्वयं मरणं न प्राप्नोति, परन्तु अन्यस्य मरणं। तो तत्र महोदय प्रयोज्य क्रिया का अस्ति? प्रयोज्य कर्ता का अस्ति महोदय? यस्मिन् कामः इच्छा एव। अस्ति। यस्मिन् इच्छा कामः एव। अस्ति। अस्तु अस्तु महोदय। यस्मिन् कामः अस्ति सः प्रयोज्यः। कामः स्वयं प्रयोजकः। अस्तु। काम इत्युक्ते मारः। हा, तौ प्रयोजकौ यस्मिन् काम अथवा इच्छा अस्ति सः प्रयोज्य। प्रयोज्यः अस्तु महोदय, अवगतं महोदय। इति। वात्सल्यस्य परिगणना न भवति वा? काम काम इत्यस्य हा, क्वचित् अनुवृत्तौ तद् कर्तुं शक्यते। यतः कामः इत्यस्य अनुवृत्तिः कृता खलु अस्माभिः अधुनैव। अत्र पश्यतु कामः एतस्य का का व्युत्पत्तिः उक्ता? अ, काम्यते इति खलु। अत्र पश्यतु काम्यते अनेन। तर्हि मम पुत्रः भवतु एषः मम पुत्रः भवतु सः पुत्रः नाम अहं तस्य पालनं कुर्याम् मातृभावेन स्तन्यं पाययेयम् तस्य जन्मदिवसतः आरभ्य सर्वविधमपि पश्येयम् तादृश अनुरागविशेषः अपि एकः कामः एव अस्ति। कामभेदः एव सः। यथा काचित् इच्छा अस्ति खलु। इच्छा अस्ति तदा एव खलु पुत्रः जातः। पुत्रः अपि जातः यदा तदा तस्य पोषणं करणीयं पालनं करणीयं प्रीत्या सह द्रष्टव्यः। सापि काचित् इच्छा एव अस्ति खलु। अतः वात्सल्यः अपि एकः कामविशेषः एव, परन्तु अ, इतरत्र प्रवृत्तिषु यः विकारः दृश्यते तादृशः विकारः नास्ति सः। अतः कामः द्विधा भवितुं यथा मया एकम् उदाहरणं दत्तं खलु। शुद्धः कामः दुष्टः कामः। कन्दर्पः इत्यत्र साधितं खलु। तत्र कम् इति एतस्य कुत्सापि अर्थः अस्ति, कम् इत्यस्य सुखमपि अर्थः अस्ति। अतः योगिनः कामः कः? ईश्वरेण सह साक्षात्कारः। तत्र भौतिकः विकारः हेतुः न भवति।
आम् केनचन पुरुषेण स्त्रियाः आकर्षणं प्राप्य अथवा कयाचित् स्त्रिया कस्यचित् पुरुषस्य आकर्षणं प्राप्य क्षणिक इन्द्रिय सन्तृप्तिनिमित्तं प्रवर्तितेन भावेन सः विकारः, सः विकारः इत्युच्यते। वस्तुतः सः अपि विकारः कदा? यदि अस्थाने प्रवृत्तिः तदा। यदि कस्याश्चित् पाणिग्रहणं विधाय धर्ममार्गेण तत्र प्रवृत्ति, तदा सः अपि न विकारः, सः धर्मः एव। धर्मार्थ किमस्ति? पुरुषार्थचतुष्टयं धर्मार्थ काम मोक्ष। धर्मः अर्थः कामः मोक्षः च। अतः पुरुषार्थचतुष्टये तस्य अन्तर्भावः भवति। अतः वात्सल्यः, वात्सल्यपि एकः कामः एव अस्ति, परन्तु सः विकाररहितः कामः, शुद्धः कामः इति वक्तुं शक्यते मन्ये। अपि च अनङ्ग इति ज्ञाने यस्य इच्छा भवति तत्र अनङ्ग इति न युज्यते खलु? हाँ हाँ, अतएव अतएव बहवः शब्दाः सन्ति खलु। सर्वस्यापि पर्यायशब्दस्य सर्वेषु अर्थेषु न भवति। समन्वयनं कदाचित् नापि न स्यात्, तथापि अस्ति। महोदयस्य किं कः प्रश्नः आसीत्? बल अच् कृतप्रत्ययः बलः पचादिभ्यः, तदनन्तरं बलः। एकक्षणं। बलः पदं तद्धितः। हाँ, अर्ष आदिभ्यो च अपि मतुबर्थे कर्तुं शक्यते, क्लेशः नास्ति। बलम् अस्य अस्ति इति बलः एवमपि भवितुमर्हति, क्लेशः नास्ति। अस्माकं पुरतः यथा प्रसङ्गः अस्ति तत्र यथा अर्थः अपेक्षितः तदनुसारं व्युत्पत्तिः कर्तुं शक्यते, नास्ति क्लेशः। चित् स्थलद्वयं दृश्यते, प्रयोजनं समानम्, अन्तो दत्तवम् इति वा। कोऽर्थः द्वितीयप्रश्नस्य महोदय? महोदय अच् इति यः कृत् अस्ति हाँ हाँ अपि हाँ, च चित् अच् चित्, इति हाँ यः तदित् अस्ति हाँ स्थलद्वयं महोदय चकार इत्यस्ति न महोदय, हाँ तस्य हाँ प्रयोजनम् एकमेव महोदय। हाँ हाँ हाँ, सूत्रमेव अस्ति चितः। आम् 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 तावत् सम्यक्। आम्। अच्युतः नै तत्पुरुषः। अत्र नै पूर्वपदस्य प्रधानता भवितुमर्हति वा? संशय। न च्युतः। हाँ महोदय मम मम प्रश्नः अस्ति, यत्र यत्र कुत्रपि नै तत्पुरुषसमासः अस्ति हम्म महोदय, तत्र नै इति यः पदमस्ति हम्म तस्य एव प्रधानता अस्ति न महोदय। किन्तु प्रायः वयं वक्तुं शक्नुमः तत्पुरुषसमासः अ, उत्तरपदार्थ प्रधानता वर्तते। तो हम्म। अत्र महोदय समन्वयं कथं क्रियते महोदय? न, वस्तुतः अच्युतः इत्यनेन कः अर्थः बुध्यते? न अच्युता तु महोदय यथा बहुव्रीहि वयं कुर्मः तत्र अविद्यमानः च्युतः, अविद्यमानं च्युता चितं यस्य सः अच्युत। चित्तं यस्य। अच्युत इत्युक्ते यदि तत्पुरुष वयं कुर्मः तर्हि महोदय नाच्युतः। हाँ अस्तु अस्तु, तर्हि तत्र वदामि। अतएव तत्र प्रायेण उत्तरपदार्थप्रधानः तत्पुरुषः इत्युक्तं, नाम प्रायेण इत्युक्तं। प्रायेण मतलब अस्तु कि मैक्सिमम। हो सकता है कि कहीं पूर्व पदार्थ प्रधान भी हो, भवति तथा, भवति तथा। अतः अन्यथा प्रायेण इति कथनस्य अपेक्षा एव न भवति स्म। अगर हमेशा सार्वत्रिक सिद्धांत यही होता कि तत्पुरुष उत्तर पदार्थ प्रधान ही है, एवं खलु, तर्हि प्रायेण इत्यस्य अपेक्षा, तर्हि साक्षात् नियमः करणीयः भवति। कः? उत्तर प्रधानस्तत्पुरुषः, बात खत्म। फिर प्रायेण लगाने की क्या जरूरत है? अर्थात मैक्सिमम, अधिकतया तत्पुरुषः उत्तर पदार्थ प्रधानः भवति, क्वचित् पूर्व पदार्थ प्रधानोऽपि भवितुमर्हति। अतः तत्र लघुकौमुदीकारः समासलक्षणानि यदा कथयति तदा सर्वत्र प्रायेण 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 इति वदति। यतः तद् इदमित्थन्तया
अन्तिमनिर्णयं वक्तुं न शक्नुमः, क्वचित् विपरीतमपि दृश्यते, तत् प्रयोगानुसारमेव भवति। अत एव अच्युतः इत्यत्र च्युतः इत्यर्थं न स्वीकर्तुं शक्नुमः खलु, न वा? च्युतः नास्ति इति एव अर्थः खलु, च्युतः इति एव प्रधानम्। न न, परन्तु उत्तरपदार्थः अस्ति खलु च्युतः। इदानीं यथा राज्ञः पुरुषः राजपुरुषः, तत्र तु पुरुषशब्दस्य एव अर्थप्रधानता भवति। अत्रापि च्युतः इत्यस्य एव खलु। च्युतः इत्यस्य अर्थप्रधानता यदि कृता, तर्हि तु यः सः अस्ति कः, विष्णुः, सः तु च्युतः भवेत्। च्युतः तु सः नास्ति, सः तु अच्युतः अस्ति इति महोदयस्य प्रश्नस्य आशयः। एवं खलु महोदय? कुत्र गतवान्? आ, अत्रैव अस्मि महोदय। महोदय, तत्र महोदय एकं सूत्रम् अस्ति, तस्माद् लुड् अचि। हा, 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 तत्र तस्मात् तत्र महोदय सिद्धान्तकौमुदीकारः कश्चित् उक्तः महोदय। कञ्चन विचारम् उक्तवान्। आम् आम् महोदय, तत्र अस्ति महोदय, अर्थ अभावे अव्ययी भावेन सहायं विकल्पते। न तथा चेत् सः नास्ति अत्र विषयः। अत्र अत्र महोदय कथं समन्वयः? यदि तथा स्यात्, अव्ययीभावेन सह यदि विकल्प्यते, तर्हि तु अच्युतम् इति स्यात्। यथा अव्ययीभावसमासः नपुंसकलिङ्गे भवति सर्वदा। सत्यं अवगम्यते वा? सत्यं सत्यं महोदय। हा। अतः प्रकृते च्युतस्य अभावः इति अर्थः न। अस्तु महोदय, अत्र महोदय को अर्थः भवति तत्पुरुषसमासे अच्युत च्युतस्य अभावः न महोदय? हा, तदपि नयर्थौ द्वौ समाख्यादौ प्रसज्य नयर्थौ द्वौ समाख्यादौ प्रसज्य पर्युदासप्रसज्यकौ। पर्युदासस्तु सदृग्राही, प्रसज्यस्तु निषेधकृत् एवमस्ति। वैयाकरणानां मते तु प्रसिद्धौ द्वौ एव अर्थौ स्तः, परन्तु अन्येपि अर्थाः उक्ताः। षड् अर्थाः सन्ति। तद् षण्णयर्थाः अपि सन्ति, परन्तु तेषाम् अन्ततः खण्डनं क्रियते, अन्ततः अर्थद्वयमेव स्वीक्रियते। अप्राशस्त्यं, तदल्पत्वं, तदभावः इत्यादयः षट् अर्थाः प्रसिद्धाः सन्ति। तेषु यः कोऽपि सङ्गतः अर्थः स्वीकर्तुं शक्यते। अत्र अभावार्थोऽपि स्वीकर्तुं शक्यते, अप्रशस्तिः, अतः च्युतस्य अभावः इत्यपि स्वीकर्तुं शक्यते, परन्तु अव्ययीभावः तु वक्तुं न शक्यते। यतः अव्ययीभावः यदि उक्तः, तर्हि तु तत्र तु नपुंसकता भवति, अच्युतम् इति भवति। एषा तु काचित् प्रसिद्धा संज्ञा अस्ति। अव्ययीभाव अस्तु। में नपुंसकलिंग ही ना हुआ करता है। अतः आमां अन्ततः तदेव कथयामि, यदि अत्र पूर्वपदप्रधानता स्वीकरणीया, तर्हि तदेव प्रायेण क्वचित् भवितुमर्हति, क्लेशः नास्ति। अस्तु हा, उत्तरपदार्थप्रधानता अपि अत्र यथा महोदय वदति तथापि युज्यते वस्तुतः, परन्तु तत्र उत्तरपदं निषेधयुक्तं प्रधानं भविष्यति। यथा समासः अस्ति खलु, च्युतः, जो गिरा नहीं है अपने आचरण से, च्युतः यानी जो गिरा है अपने आचरण से। नया समास जाता यदि, मतलब कि न च्युतः अच्युतः। अतः उत्तरपद प्रधानतायाः स्वीकारे अपि अत्र क्लेशः नास्ति महोदय। अस्तु, किन्तु किन्तु वस्तुतः महोदय अभावस्य प्रधानता। तदेव समास शक्ति कारणात् जो उत्तर पद है च्युत, उसमें निषेध का संक्रमण हो जाएगा अस्तु महोदय। इति अस्ति। अस्तु अस्तु, धन्यवादः महोदय। अन्यः प्रश्नः कोऽपि अस्ति चेत् वदन्तु मान्यः। तर्हि एकक्षणम् एतदपि करोमि एव स्मरणार्थम्। अग्रिमः अस्माकं भविष्यति पञ्चविंशः पाठः। पञ्चविंशः पाठः। महोदय, इ- हाँ। इत्युक्ते महोदय, यत् यथा लोकनाथ इति हम्म। समस्तपदमस्ति, हम्म। तत्पुरुष समासे लोकस्य नाथ, हम्म।
बहुव्रीहि समास से लोकनाथ यस्य सः। महोदय, लोकः वयं नाथः यस्य। यस्य सः प्रायेण वयं वदामः सन्दर्भेणैव ज्ञातव्य, किन्तु हम्म। महोदय स्वरभेदेनैव ज्ञातव्य न महोदय। हाँ, स्वरा। तत्पुरुष समासे अंतो तत्वम् अस्ति, बहुव्रीहि पूर्वपदस्य यः स्वरः अस्ति सः एव तिष्ठति। हाँ हाँ, तत्तु स्वराः तु अर्थनिर्णये महत्वपूर्णाः भवन्ति, परन्तु अद्यतनकाले समासस्य निर्णयः अपि कर्तुं शक्यते न महोदय। निश्चयेन निश्चयेन, किन्तु अद्यतनकाले लौकिकसंस्कृते स्वरपरंपरा प्रायः लुप्ता अस्ति। केवल व्याकरण के अध्ययन तक ही सीमित रह गई, अधिकाधिक वेद मंत्रों में, बस। अन्यथा स्वरेण या व्यवस्था बोध्यते, तां व्यवस्थां वयं प्रसंगेन जानन्तः स्मः अधुनातनकाले। प्रसंगः नाम कथं? कोई राजा भिक्षु के पास से गुजर रहा है, तो राजा बोला, अरे भिक्षुक, मैं लोकनाथ हूं। तो समझ लेना है कि षष्ठी तत्पुरुष है। और वही भिक्षुक उस राजा को बोलता है कि अरे राजा, तो क्या हुआ, मैं भी लोकनाथ हूं। तो वहीं समझ लेना है कि भैया, ये भिखारी लोकनाथ कैसे हो सकता है, इसलिए बहुरी ही है। लोका नाम नाथ है लोकनाथ, लोका नाथ है यस्य सः लोकनाथ। हाँ, लौकिक संस्कृते इदानीं तत्र अन्तोदात्तत्वं पूर्वपदप्रकृतिस्वरः इति लेखने व्यवहारः नास्ति। लेखनं तु दूरे तिष्ठतु, उच्चारणे अपि व्यवहारः नास्ति। उच्चारणे अपि नास्ति सम्यक्। अतः अधुनातनकाले सा स्वरव्यवस्था प्रसङ्गानुरोधेन ज्ञायते। वस्तुतः आदौ प्रसङ्गः एव, सत्यं वदामः यदि आदौ प्रयोगः एव, स्वरः तु पश्चात् अस्ति। वस्तुतः शास्त्रीयः स्वरः पश्चात् अस्ति। शास्त्रीय नाम स्वरनिर्देशः, अष्टाध्याय्यां स्वरप्रकरणं, स्वरव्यवस्था, सा एका पश्चात् कृता कल्पना अस्ति। पूर्वं तथा भवति स्म। अब अन्तोदात्तस्वर है यदि, तर्हि तु उच्चारणे एव, तस्य स्वरस्य श्रवणेनैव जनः जानन्ति स्म, ओह अन्तोदात्तस्वर, अरे हाँ हाँ, ये वाला समास है, यहाँ पर ये भाव है इसका। समास में उसका भी नहीं, वो अंडरस्टूड हो जाता था अर्थ अपने आप ही। पूर्व पद प्रकृति स्वर के चलते बहुव्रीहि, किसी ने पूर्व पद प्रकृति स्वर का उच्चारण किया, अच्छा अच्छा, नहीं नहीं, बहुव्रीहि विवक्षित है इसे, वो व्यवहार से ही सिद्ध होता था, हो जाता था। तर्हि पाणिनिना सह व्यवहारः संकलितः, तं व्यवहारं पुरस्कृत्य सः अनुशासनं कृतवान्। क्योंकि स्वर विषयक वाग व्यवहार हो अथवा स्वर रहित शब्द व्यवहार हो, शब्दः तु आदौ, व्याकरणं पश्चात्, एषा कल्पना सर्वापि अनन्तरमेव। सत्यं सम्यक्। महोदय। सम्यक्, धन्यवादः महोदय, धन्यवादः। अस्तु, तर्हि मङ्गलं कुर्मः। ॐ विश्वानि देव सवितर्तुरितानि परासुवः, यद्भद्रं तन्न आसुवः, यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः, सेव्यतामक्षयो धीराः, सश्रिय चामृताय च। एवञ्च अमरकोशः इत्याख्यस्य ग्रन्थस्य स्वर्गवर्गस्य अस्माकं क्रमे एषः 24तमः पाठः सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमविषयमादाय उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः, भवद्भ्यः श्रोतृभ्यः।